श्रीरुद्राभिषेकम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रा उतोत इशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात शिवतमा शिवम् बभोवते धनुः शिवा शरव्यायातवतयारो रुद्रमृडया या ते रुद्रशिवा तनुरघोरापापकाशिनी तया रस्तनुवासन्तमया गिरिशन्दाभिजागशीः या विषुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गेत्रताङ्गुरमाहिगुंसे पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा यथा नः असत् अभ्यवोचदधिभक्ता प्रथमो दैव्याभिषत् अहिकिश्च सर्वाञ्जम्भयम् सर्वाश्च यातु धान्यः असौ व्यस्ताम्र अर्णमुद बभ्रः चेमागुम् रुद्रा अभितो दीक्षश्रुताः सहस्रसो वैशागुम् जड असयो असंयोप सर्पतिरीलग्न विलोहितः उतैनं गोपा अदृशन्नदृशन्नुत हार्यः उदैनम् विश्वाभूतानि स धृष्टो मृणजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीषुषे अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयो राज्ञियोऽ्याम् याश्च ते हस्त इषपः भगवो वप अवदत्य धनस्त्वघुम् शुधे निशेर्यशल्यानाम् मुखा शिवो नः सुमना भवनः कपर्तिभाविशल्यो बाणपा गुम्बुता अने सन् नस्येषवभुनस्य निषङ्गतिः यातेः धर्मेढुष्टमहस्ते बभूवदे धनुः यास्मान् विश्वदस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्त्वायुथा जानादताय जा धृष्णवे उपाभ्यामुदते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान्नृणक्तु विश्वतः अथो य इषुधिस्त अस्मन्निधेहिताम् नमो हिरण्यबाहवेशे नान्ये दिशां च बदले नमो नमो वृक्षेभ्य हरिकेशेभ्य पशूनां वदले नमो नम सस्पिञ्जरायुश्रीमते पथीनां वदजे नमो नमो बभ्रुषाय विव्याथिनेनाम् वदजे नमो नमो हरिकेशायवीतिने पुष्टानां पदजे नमो नमो भवस्य हे यत्ते जगतां पदजैन मानवारुद्राय ददाविने क्षेत्राणां पदजैन मानवः सुताया नमो पदजैन मानमारोहिताय स्थपदजय वृक्षानां पदजैन नमो मन्त्रिणे वा निजाय कक्षानाम् पद नमो न वा न वा भुवन्तजय वारिवस्कृतायौषधीनाम् पद जैनवानमवृच्चैर्घोषाया क्रन्दय पदजे नमो नमःकृत्सविय धावते सत्त्वनां पदजे नमः नमः सहमानाय निव्याथिन आ व्याथिनीनां पदजे नमो नमः ककुभाय निषङ्गिने सेनानां पदजे नमो नमो निषङ्गिन इषुधिमते तस्कराणां पदजे नमो नमो वञ्चते परिवञ्चते स्थाय